आसत्येन रजसा वर्तमानो निवेशयन्नमृतं वर्त्यञ्च हिरण्ययेन सविता रतेना देवो याति भुवना विभश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिपशूनां सदुष्पदा मुदसत्पिबतां निष्क्रीतोऽयं यज्ञियं वागमेतुराय स्पोषा यजमानस्य सन्दो ॐमदिदेवता प्रत्यदिदेवता सहिताय आदित्याय नमः ॐमाप्यायश्वसमेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गते अप्सु मे सोमो अप्रवीतन्दर्विश्वानि भेषजा अग्निश्च विश्वशम्भुवमापश्य विश्वभेषजीः गौरीमिमाय सलिलानि तक्षत्येकपती त्विपती सा सदुष्पती अष्टापती नवपती बभूवुषि सहस्राक्षरा परमे व्योमन् ॐमदिदेवता प्रत्यदिदेवता सहिताय सोमाय नमः ॐ अग्निर्मूर्तादिवः खगोत्पतिपृथिव्या अयम् अपाकुं रेतागुंसि जिन्वति स्योना पृथिविपवा ऋक्षरा निवेशनी यच्चानश्चर्म सप्रताः क्षेत्रस्य पतिना वयकुंहितेनेव जयामसि घामश्वं वोष इत्वासनो मृटादितृसे ॐमदिदेवता प्रत्यदिदेवतात् सगिताय अङ्गारखाय नमः ॐ उत्पुत्य स्वाग्ने प्रतिजागृह्येणमिष्टापूर्ते सगुं सृजेतामयं च पुनः कृन्दकस्त्वा पितरं युवानमन्वातागुंसी त्वयि दन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधानि दते पथं समूढमस्य पागुंसुरे विष्णोरराडमसि विष्णो भृष्टमसि विष्णो स्नप्त्रे स्तो विष्णो स्यूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐमदिदेवता प्रत्यदिदेवता सगिताय बुधाय नमः ॐ बृहस्पते अतियदर्यो अर्हात्युमद्विबाधिक्रतुमज्जनेषु यद्दीतयश्च वसत्त प्रजा दत्तदस्मासुत्र विनन्ते हि चित्रम् इन्द्रमरुत्व इह पाहि सोमं यथाचार्याते अभिवस्सुदस्य तव प्रणीती तव शूरशर्मन्ना विवासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमदस्सुरुषो येन आवह सपुत्निया उपमा अस्य विष्टाः सदश्च योनिमसदश्च विवह ॐमदिदेवता प्रत्यदिदेवता सगिताय बृहस्पतये नमः ॐ प्रवशुक्राय बाणवे वरत्वगुं हव्यं मदिं चाग्नये सुभूतं यो दैव्यानि मानुषा जनूगुष्यन्दर्विश्वाणि विद्मना जिगाति इन्द्राणि मासु नारिषु सुपत्नीमहमश्रवम् न ह्यश्या अपरञ्चन जरसामरते पतिः इन्द्रं वो विश्वतस्परीहवामहे जनेभ्यः अस्माकमस्तु केवलः ॐमदिदेवता प्रत्यदिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरपिष्टय आपो भवन्तु पीतये संयोरभिश्रवन्तु नः प्रजापतेन त्वदेतान्यन्यो विश्वाजातानि परितापभूव
यत् कामास्ते जुहुमस्तन्नो अस्तु वयः कुस्याम पतयोरयीणाम् इमं यमप्रस्तरमाहि सीताङ्किरोऽपि पितृभिः संविधानः आत्वा मन्त्रा कविसस्तावहन्त्वे नाराजन् हविषामादयश्व ओमदिदेवता प्रत्यदिदेवता सगिताय शनैश्चराय नमः ॐ खयानश्चित्र आपुवतूति सदा वृत्तः सका खया शशिष्टया वृथा आयङ्गौ वृष्णिरक्रमीतसनन्मातरं पुनः पितरं च प्रयन्सुवः यत्ते देवी निर्नुतिरावबन्धत्तामक्रीवा स्वविचर्त्यम् इदं ते तत्विश्याम्यायुषो नमत्या तथा जीव पिदुमत्तिप्रमुक्तः ओमदिदेवता प्रत्यदिदेवता सहिताय राहवे नमः ॐ खेदुं गृण्वन्न केतवेभेशो मर्या अभेशसे समुषद्विरजायताः ब्रह्मदेवानां पदवी कवीनां ऋषिद्विप्राणामहिषो मृगाणां स्येनो कृत्राणागुष्वति दिर्वनानागुं सोमः पवित्रमत्येदिरेपन् सचित्रचित्रं चिदयन्तमस्मे चित्रक्षत्रचित्रतामं त्वयोताम् चन्द्रं भ्रयिं पूरुवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणते युवश्व ॐमदिदेवता प्रत्यदिदेवता सहितेऽप्यक्केदुभ्यो नमः ॐमादित्यादिनवग्रहदेवताभ्यो नमो नमः ॐ शान्ति शान्ति शान्तिः।